अथ श्री कनकधारास्तोत्रम् अङ्गं हरेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनैव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायः मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपा प्रणिहितानि गतागतानि मालार्दृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायः विश्वामरेन्द्रपदवे भ्रमदानदक्ष मानन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमेक्षणार्ध मिन्दीवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्द मानन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपाक्ष्मनेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनायः वाह्यन्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिललितोरसिकैटभारेर्धाराधरे स्फुरति या तडितङ्गनेव मातुः समस्तजगतां महनीयमूर्तिर्भद्राणि मे दिशतु भार्गवनन्दनायः प्राप्तं पदं प्रथमतः किल यत् प्रभावान् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमेक्षणार्धम् मन्दालसं च मकरालय कन्यकायाः दद्यादयानुपवनो द्रविडाम्बुधारा मस्मिन्न किञ्चन विहङ्गशिशो विषण्ये दुष्कर्मधर्ममपनीय चिराय दूरम् नारायणप्रणयिनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि ययार्दयार्द दृष्टा त्रिविष्टपपदं सुलभं लभन्ते दृष्टिप्रहिष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करभीष्टरायः गिरिदेवतेति गरुडध्वजसुन्दरीते शाकम्भरीति शशिशेखरवल्लभेते सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्मै नमस्त्रिभुवनैकगुरोत्तरुण्यै श्रुत्यै नमस्तु शुभकर्मफलप्रसूत्यै रत्यै नमस्तु रमणीयगुणार्णवायै शक्त्यै नमस्तु शतपत्रनिकेतनायै पुष्ट्यै नमस्तु पुरुषोत्तमवल्लभायै नमोस्तु नालिकनिभाननायै नमोस्तु दुग्धोदधिजन्मभूत्यै नमोस्तु सोमामृतसोदरायै नमोस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासना विधिः
सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसे स्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम् दिग्धस्थिभिः कनककुम्भमुखावसृष्ट सर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मां किञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाः स्तुवन्ति ये स्तुतिभिरमुभिरन्वं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयः। अथ श्री महालक्ष्मीस्तोत्रम्। श्रीगणेशाय नमः। श्रीपराशर उवाच सिंहासनगतः शक्रः सम्प्राप्य त्रिदिवं पुनः देवराज्ये स्थितो देवीं तुष्टावाब्जकरां ततः इन्द्र उवाच नमस्ते सर्वलोकानां जननी मञ्जसम्भवां श्रेयमुन्निद्रपद्माक्षीं विष्णुवक्षस्थलस्थितां पद्मालयां पद्मकरां पद्मपत्रनिभेक्षणां वन्दे पद्ममुखीं देवीं पद्मनाभप्रियाम्यहं त्वं सिद्धिस्त्वं स्वधा स्वाहा सुधा त्वं लोकपावनी सन्ध्या रात्रिः प्रभाभूतिर्मेधा श्रद्धा सरस्वती यज्ञविद्या महाविद्या गुह्यविद्या च शोभने आत्मविद्या च देवी त्वं विमुक्तिफलदायिनी आन्विच्छिकी त्रयी वार्ता दण्डनीतिस्त्वमेव च सौम्या सौम्यैर्जगद्रूपे त्वयैतद्देवि पूरितं का त्वन्या त्वमृते देवी सर्वयज्ञमयं वपुः आध्यास्ते देवदेवस्य योगचिन्त्यं गदाभृतः त्वया देवी परित्यक्तं सकलं भुवनत्रयं विनष्टप्रायमभवत्व येदानीं समेधितं दारः पुत्रास्तथागारं सुहृद्धान्यधनादिकं भवत्येतन्महाभागे नित्यं तद्वीक्षणान्नृणां शरीरारोग्यमैश्वर्यमरिपक्षक्षयः सुखं देवी त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभं त्वमम्बा सर्वभूतानां देवदेवो हरिः पिता त्वयैतद्विष्णुना चाम्ब जगद्व्याप्तं चराचरं मनः कोशस्तथा गोष्ठं मा गृहं मा परीक्षदं मा शरीरं कलत्रं च त्यजेथः सर्वपावने मा पुत्रान् मा सुहृद्वर्गा मा पशूनां विभूषणं त्यजेथा मम देवस्य विष्णुर्वक्षस्थलाश्रये सत्त्वेन सत्यशौचाभ्यां तथा शीलादिभिर्गुणैः त्यजन्ते ते नरा सद्यः सत्यक्ता ये त्वयामले त्वयावलोकितः सद्यः शीलाद्यैरखिलैर्गुणैः कुलैश्वर्यश्च पूजन्ते पुरुषाः निर्गुणा अपि सश्लाद्यः सगुणे धन्यः
स कुलीनः स बुद्धिमान् स सुरः स च विक्रान्तो यस्त्वया देवि वीक्षितः सद्यो वैगुण्यमायान्ति शीलाद्यः सकला गुणाः पराङ्मुखी जगद्धात्रे यस्य त्वं विष्णुवल्लभे न ते वर्णयितुं शक्ता गुणान् जिह्वापि देधसे प्रसीद देवि पद्माक्षी मास्मां त्याक्षिः कदाचनः। श्रीपराशर उवाच एवं श्रीः संस्तुता सम्यक् प्राह हृष्टा शतक्रतुं शृण्वन्ता सर्वदेवानां सर्वभूतस्थिता द्विज। श्रीरुवाच परितुष्टास्मि देवेश स्तोत्रेणानेन ते हरेः वरं वृणीष्व यस्त्विष्टो वरदाहं तवागता। इन्द्र उवाच वरदा यदि मे देवी वरार्हो यदि वाप्यहं त्रैलोक्यं न त्वया त्याज्य एषं मेस्तु वरः परः स्तोत्रेण यस्तवैतेन त्वां तुष्यस्तब्धिसम्भवे स त्वया न परित्याज्यो द्वितीयोऽस्तु वरो मम। श्रीरुवाच त्रैलोक्यं त्रिदशः श्रेष्ठ न सत्यक्षामि वासव दत्तो वरो मयायं ते स्तोत्राराधनतुष्ट्या यश्च सायं तथा प्रातः स्तोत्रेणानेन मानवः स्तोष्यते चेन्न तस्याहं भविष्यामि पराङ्मुखी। श्रीपराशर उवाच एवं वरं ददो देवी देवराजाय वै पुरा मैत्रेय श्रीर्महाभागा स्तोत्राराधनतोषिता भृगोख्यातां समुत्पन्ना श्रीः पूर्वमुदधेः पुनः देवदानवयत्नेन प्रसूतामृतमन्थने। एवं यदा जगत्स्वामी देवराजो जनार्दनः अवतारः करोत्येषा तदा श्रेष्ठस्य हायिनी पुनश्च पद्मा सम्भूता यदादित्यो भवद्धरिः यदा च भार्गवो रामस्तदा भूद्धरणित्वियं राघवत्वे भवत्सीता रुक्मिणी कृष्णजन्मनि। अन्येषु चावतारेषु विष्णुरेखानपायिनी देवत्वे देवदेहेयं मानुषत्वे च मानुषी विष्णुर्देहानुरूपां वै करोत्येषात्मनस्तनुं यश्चैतशृणुया जन्म लक्ष्म्या पञ्च पठेन्नरः श्रियो न विच्युतिस्तस्य गृहे यावत् कुलत्रयं पठ्यते येषु चैवर्षे गृहेषु श्रीस्तवं मुने अलक्ष्मीः कलहाधारा न ते स्वास्ते कदाचनः एतत्ते कथितं ब्रह्मन् यन्मा त्वं परिपृच्छसि क्षीराब्धोऽसिर्यथा जाता पूर्वं भृगुसुता सती। इति श्री विष्णुपुराणे महालक्ष्मीस्तोत्रं सम्पूर्णम्। अथ श्री सूक्तम् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवी जुषतां कां सोऽस्मितां हिरण्यप्रकारार्मार्दां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे
आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतेऽस्मु राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुप्तिपाशामलां ज्येष्ठा अलक्ष्मीं नाशाम्यहम् अभूति समृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं मनसः कामनाकूतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिक्लितवस मे गृहे नीचदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दास्योऽस्वान्विन्देयं पुरुषानहं यः शुचिप्रयतो भूत्वा जुह्यादाज्यमन्वहम् सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् पद्मानने पद्म उरु पद्माक्षी पद्मसम्भवे त्वं मा भजस्व पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदाये गोदाये धनदाये महाधने धनं मे जुषतां देवी सर्वकामाश्च देहि मे पुत्रपौत्रधनं धान्यं हस्त्यस्वादिगवे रथं प्रजानां भवसि माता आयुष्मन्तं करोतु मां धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते वैनतेय सोमं पीबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्य न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां त्रिसूक्तं जपेत् सदा वर्षन्तुं ते विभावरी दिवो अभ्रस्य विद्युतः रोहन्तु सर्वबीजान् यवब्रह्मा द्विषोजहि पद्मप्रिये पद्मिनी पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधस्त्व या सा पद्मासनस्था विपुल कटितटी पद्मपत्रायताक्षी गम्भीरावर्तनाभिस्तनभर नमिता शुभ्रवक्त्रोत्तरीया लक्ष्मीर्दिव्ये गजेन्द्रैर्मणिगण खचितैस्नापिता हेमकुम्भे नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपां कुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वराङ्कुशोपासमभीतिमुद्रां करैर्वहन्तीं कमलासनस्थां बालार्ककोटिं प्रतिभां त्रिनेत्रां भजेऽहमाद्यां जगदीश्वरीं त्वां
सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते नारायणि नमोऽस्तुते नारायणि नमोऽस्तुते सरसिजनिलये सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम् विष्णुपत्नी क्षमां देवीं माधवीं माधवप्रियां विष्णुः प्रियसखीं देवीं नमाम्यच्युतवल्लभां महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् श्रीवर्चस्य मायुष्यमारोग्य मा विधात् पवमान् महीयते धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः ऋणरोगादिदारिद्र्य पापक्षुदपमृत्यवः भयशोकमनस्तापा नश्यन्तु मम सर्वदा ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ शान्तिः शान्तिः शान्तिः। अथ श्री कनकधारास्तोत्रम् अङ्गं हरेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनैव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपा प्रणिहितानि गतागतानि मालार्दृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायः विश्वामरेन्द्रपदवे भ्रमदानदक्ष मानन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमेक्षणार्ध मिन्दीवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्द मानन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपाक्ष्मनेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः बाह्यन्तरे मधुजितः श्रितकौस्तुभेया हारावलेव हरनीलमये विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिललितोरसिकैटभारेर्धाराधरे स्फुरति या तडितङ्गनेव मातुः समस्तजगतां महनीयमूर्तिर्भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः किल यत् प्रभावान् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमेक्षणार्धम् मन्दालसं च मकरालय कन्यकायाः दद्यादयानुपवनो द्रविडाम्बुधारा मस्मिन्न किञ्चन विहङ्गशिशो विषण्ये दुष्कर्मधर्ममपनीय चिराय दूरम् नारायण प्रणयिनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि ययार्दयार्द दृष्टा त्रिविष्टपपदं सुलभं लभन्ते दृष्टिप्रहिष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करभीष्टरायः
गिरिदेवतेति गरुडध्वजसुन्दरीते शाकम्भरीति शशिशेखरवल्लभेते सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्मै नमस्त्रिभुवनैकगुरोत्तरुण्यै श्रुत्यै नमस्तु शुभकर्मफलप्रसूत्यै रत्यै नमस्तु रमणीयगुणार्णवायै शक्त्यै नमस्तु शतपत्रनिकेतनायै पुष्ट्यै नमस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालिकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसे स्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यं दिग्धस्थिभिः कनककुम्भमुखावसृष्ट सर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मां किञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाः स्तुवन्ति ये स्तुतिभिरमुभिरन्वं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयः। अथ श्री महालक्ष्मीस्तोत्रम्। श्रीगणेशाय नमः। श्रीपराशर उवाच सिंहासनगतः शक्रः सम्प्राप्य त्रिदिवं पुनः देवराज्ये स्थितो देवीं तुष्टावाब्जकरां ततः इन्द्र उवाच नमस्ते सर्वलोकानां जननी मञ्जसम्भवां श्रेयमुन्निद्रपद्माक्षीं विष्णुवक्षस्थलस्थितां पद्मालयां पद्मकरां पद्मपत्रनिभेक्षणां वन्दे पद्ममुखीं देवीं पद्मनाभप्रियाम्यहं त्वं सिद्धिस्त्वं स्वधा स्वाहा सुधा त्वं लोकपावनी सन्ध्यारात्रिः प्रभाभूतिर्मेधा श्रद्धा सरस्वती यज्ञविद्या महाविद्या गुह्यविद्या च शोभने आत्मविद्या च देवी त्वं विमुक्तिफलदायिनी आन्वीक्षिकी त्रयी वार्ता दण्डनीतिस्त्वमेव च सौम्या सौम्यैर्जगद्रूपै त्वयैतद्देवि पूरितं का त्वन्या त्वमृते देवी सर्वयज्ञमयं वपुः आध्यास्ते देवदेवस्य योगचिन्त्यं गदाभृतः त्वया देवी परित्यक्तं सकलं भुवनत्रयं विनष्टप्रायमभवत्व येदानीं समेधितं दारः पुत्रास्तथागारं
सुहृद्धान्यधनादिकं भवत्येतन्महाभागे नित्यं तद्वीक्षणान्नृणां शरीरारोग्यमैश्वर्यमरिपक्षक्षयः सुखं देवी त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभम् त्वमम्बा सर्वभूतानां देवदेवो हरिः पिता त्वयेतद्विष्णुना चाम्ब जगद्व्याप्तं चराचरं मनः कोशस्तथा गोष्ठं मा गृहं मा परीक्षदं मा शरीरं कलत्रं च त्यजेथः सर्वपावने मा पुत्रान् मा सुहृद्वर्गा मा पशूनां विभूषणं त्यजेथा मम देवस्य विष्णुर्वक्षस्थलाश्रये सत्त्वेन सत्यशौचाभ्यां तथा शीलादिभिर्गुणैः त्यजन्ते ते नरा सद्यः सत्यक्ता ये त्वयामले त्वयावलोकितः सद्यः शीलाद्यैरखिलैर्गुणैः कुलैश्वर्यश्च पूजन्ते पुरुषाः निर्गुणा अपि सश्लाघ्यः स गुणे धन्यः स कुलीनः स बुद्धिमान् स सुरः स च विक्रान्तो यस्त्वया देवि वीक्षितः सद्यो वैगुण्यमायान्ति शीलाद्यः सकला गुणाः पराङ्मुखी जगद्धात्रे यस्य त्वं विष्णुवल्लभे न ते वर्णयितुं शक्ता गुणान् जिह्वापि देधसे प्रसीद देवि पद्माक्षी मास्मां त्याक्षिः कदाचनः। श्रीपराशर उवाच एवं श्रीः संस्तुता सम्यक् प्राह हृष्टा शतक्रतुं शृण्वन्ता सर्वदेवानां सर्वभूतस्थिता द्विज। श्रीरुवाच परितुष्टास्मि देवेश स्तोत्रेणानेन ते हरेः वरं वृणीष्व यस्त्विष्टो वरदाहं तवागता। इन्द्र उवाच वरदा यदि मे देवी वरार्हो यदि वाप्यहं त्रैलोक्यं न त्वया त्याज्य एषं मेस्तु वरः परः स्तोत्रेण यस्तवैतेन त्वां तुष्यस्तब्धिसम्भवे स त्वया न परित्याज्यो द्वितीयोऽस्तु वरो मम। श्रीरुवाच त्रैलोक्यं त्रिदशः श्रेष्ठ न सत्यक्षामि वासव दत्तो वरो मयायं ते स्तोत्राराधनतुष्ट्या यश्च सायं तथा प्रातः स्तोत्रेणानेन मानवः स्तोष्यते चेन्न तस्याहं भविष्यामि पराङ्मुखी। श्रीपराशर उवाच एवं वरं ददो देवी देवराजाय वै पुरा मैत्रेय श्रीर्महाभागा स्तोत्राराधनतोषिता भृगोख्यातां समुत्पन्ना श्रीः पूर्वमुदधे पुनः देवदानवयत्नेन प्रसूतामृतमन्थने। एवं यदा जगत्स्वामी देवराजो जनार्दनः अवतारः करोत्येषा तदा श्रीस्तस्य हायिनी पुनश्च पद्मा सम्भूता यदादित्यो भवद्धरिः यदा च भार्गवो रामस्तदा भूद्धरणित्वियं राघवत्वे भवत्सीता रुक्मिणी कृष्णजन्मनि। अन्येषु चावतारेषु विष्णुरेखानपायिनी देवत्वे देवदेहेयं मानुषत्वे च मानुषी विष्णुर्देहानुरूपां वै करोत्येषात्मनस्तनुं यश्चैतशृणुया जन्म लक्ष्म्या पञ्च पठेन्नरः श्रियो न विच्युतिस्तस्य गृहे यावत् कुलत्रयं पठ्यते येषु चैवर्षे गृहेषु श्रीस्तवं मुने
अलक्ष्मीः कलहाधारा न ते स्वास्ते कदाचनः एतत्ते कथितं ब्रह्मन् यन्मा त्वं परिपृच्छसि क्षीराब्धोऽसिर्यथा जाता पूर्वं भृगुसुता सती। इति श्री विष्णुपुराणे महालक्ष्मीस्तोत्रं सम्पूर्णम्। अथ श्रीसूक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम्। अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवी जुषतां। कां सोऽस्मितां हिरण्यप्रकारार्मार्दां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां। तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः। तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः। उपैतु मां देवसखः कीर्तिश्च मणिना सह। प्रादुर्भूतेऽस्मु राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुप्तिपाशामलां ज्येष्ठा अलक्ष्मीं नाशाम्यहम्। अभूतिसमृद्धिं च सर्वां निर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम्। ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं। मनसः कामनाकूतिं वाचः सत्यमसीमहि। पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दम। श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिक्लितवसमे गृहे। नीचदेवीं मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं। चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह। आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं। सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह। ताम आवह जातवेदो लक्ष्मीमनपगामिनीं। यस्यां हिरण्यं प्रभुतं गावो दास्योऽस्वान् विन्देयं पुरुषानहम्। यः शुचिप्रयतो भूत्वा जुहुयादाज्यमन्वहम्। सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। पद्मानने पद्म उरु पद्माक्षी पद्मसम्भवे। त्वं मा भजस्व पद्माक्षी येन सौख्यं लभाम्यहम्। अश्वदाये गोदाये धनदाये महाधने। धनं मे जुषतां देवी सर्वकामाश्च देहि मे। पुत्रपौत्रधनं धान्यं हस्त्यस्वादिगवे रथं। प्रजानां भवसि माता आयुष्मन्तं करोतु मां। धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः। धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते। वैनतेय सोमं पीबतु वृत्रः। सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः। न क्रोधो न च मात्सर्य न लोभो नाशुभा मतिः। भवन्ति कृतपुण्यानां भक्तानां त्रिसूक्तं जपेत् सदा। वर्षन्तुं ते विभावरी दिवो अभ्रस्य विद्युतः। रोहन्तु सर्वबीजान् यव ब्रह्मा द्विषोजहि। पद्मप्रिये पद्मिनी पद्महस्ते
पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधस्त्व या सा पद्मासनस्था विपुल कटितटी पद्मपत्रायताक्षी गम्भीरावर्तनाभिस्तनभर नमिता शुभ्रवक्त्रोत्तरीया लक्ष्मीर्दिव्ये गजेन्द्रैर्मणिगण खचितैस्नापिता हेमकुम्भे नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वराङ्कुशोपासमभीतिमुद्रां करैर्वहन्तीं कमलासनस्थां बालार्ककोटिं प्रतिभां त्रिनेत्रां भजेऽहमाद्यां जगदीश्वरीं त्वां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते नारायणि नमोऽस्तु ते नारायणि नमोऽस्तु ते सरसिजनिलये सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम् विष्णुपत्नी क्षमां देवीं माधवीं माधवप्रियां विष्णुः प्रियसखीं देवीं नमाम्यच्युतवल्लभां महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् श्रीवर्चस्य मायुष्यमारोग्य मा विधात् पवमान्महीयते धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः ऋणरोगादिदारिद्र्य पापक्षुदपमृत्यवः भयशोकमनस्तापा नश्यन्तु मम सर्वदा ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ शान्तिः शान्तिः शान्तिः। अथ श्री कनकधारास्तोत्रम् अङ्गं हरेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनैव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायः मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपा प्रणिहितानि गतागतानि मालार्दृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायः विश्वामरेन्द्रपदवे भ्रमदानदक्ष मानन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमेक्षणार्ध मिन्दीवरोदरसहोदरमिन्दिरायः आमीलिताक्षमधिगम्य मुदा मुकुन्द मानन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपाक्ष्मनेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनायः बाह्यन्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः
कालाम्बुदालिललितो रसिकैटभारेर्धाराधरे स्फुरति या तडितङ्गनेव मातुः समस्तजगतां महनीयमूर्तिर्भद्राणि मे दिशतु भार्गवनन्दनायः प्राप्तं पदं प्रथमतः किल यत् प्रभावान् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमेक्षणार्धम् मन्दालसं च मकरालय कन्यकायाः दद्यादयानुपवनो द्रविडाम्बुधारा मस्मिन्न किञ्चन विहङ्गशिशो विषण्ये दुष्कर्मधर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि ययार्दयार्द दृष्टा त्रिविष्टपपदं सुलभं लभन्ते दृष्टिप्रहिष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करभीष्टरायः गिरिदेवतेति गरुडध्वजसुन्दरीते शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्मै नमस्त्रिभुवनैकगुरोत्तरुण्यै श्रुत्यै नमस्तु शुभकर्मफलप्रसूत्यै रत्यै नमस्तु रमणीयगुणार्णवायै शक्त्यै नमस्तु शतपत्रनिकेतनायै पुष्ट्यै नमस्तु पुरुषोत्तमवल्लभायै नमोस्तु नालिकनिभाननायै नमोस्तु दुग्धोदधिजन्मभूत्यै नमोस्तु सोमामृतसोदरायै नमोस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसे स्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम् दिग्धस्थिभिः कनककुम्भमुखावसृष्ट सर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाः स्तुवन्ति ये स्तुतिभिरमुभिरन्वं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयः। अथ श्री महालक्ष्मीस्तोत्रम्। श्रीगणेशाय नमः। श्रीपराशर उवाच सिंहासनगतः शक्रः सम्प्राप्य त्रिदिवं पुनः देवराज्ये स्थितो देवीं तुष्टावाब्जकरां ततः। इन्द्र उवाच
नमस्ते सर्वलोकानां जननी मम जसंभवां श्रेयमुन्निद्रपद्माक्षीं विष्णुवक्षस्थलस्थितां पद्मालयां पद्मकरां पद्मपत्रनिभेक्षणां वन्दे पद्ममुखीं देवीं पद्मनाभप्रियाम्यहम् त्वं सिद्धिस्त्वं स्वधा स्वाहा सुधा त्वं लोकपावनी सन्ध्या रात्रिः प्रभाभूतिर्मेधा श्रद्धा सरस्वती यज्ञविद्या महाविद्या गुह्यविद्या च शोभने आत्मविद्या च देवी त्वं विमुक्तिफलदायिनी आन्वीक्षिकी त्रयी वार्ता दण्डनीतिस्त्वमेव च सौम्या सौम्यैर्जगद्रूपै त्वयैतद्देवि पूरितं का त्वन्या त्वमृते देवी सर्वयज्ञमयं वपुः आध्यास्ते देवदेवस्य योगचिन्त्यं गदाभृतः त्वया देवी परित्यक्तं सकलं भुवनत्रयं विनष्टप्रायमभवत्व येदानीं समेधितं दारः पुत्रास्तथागारं सुहृद्धान्यधनादिकं भवत्येतन्महाभागे नित्यं तद्वीक्षणान्नृणां शरीरारोग्यमैश्वर्यमरिपक्षक्षयः सुखं देवी त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभं त्वमम्बा सर्वभूतानां देवदेवो हरिः पिता त्वयैतद्विष्णुना चाम्ब जगद्व्याप्तं चराचरं मनः कोशस्तथा गोष्ठं मा गृहं मा परिक्षदं मा शरीरं कलत्रं च त्यजेथः सर्वपावने मा पुत्रान् मा सुहृद्वर्गा मा पशूनां विभूषणं त्यजेथा मम देवस्य विष्णुर्वक्षस्थलाश्रये सत्त्वेन सत्यशौचाभ्यां तथा शीलादिभिर्गुणैः त्यजन्ते ते नरा सद्यः सत्यक्ता ये त्वयामले त्वयावलोकितः सद्यः शीलाद्यैरखिलैर्गुणैः कुलैश्वर्यश्च पूजन्ते पुरुषाः निर्गुणा अपि सश्लाद्यः स गुणे धन्यः स कुलीनः स बुद्धिमान् स सुरः स च विक्रान्तो यस्त्वया देवि वीक्षितः सद्यो वैगुण्यमायान्ति शीलाद्यः सकला गुणाः पराङ्मुखी जगद्धात्रे यस्य त्वं विष्णुवल्लभे न ते वर्णयितुं शक्ता गुणान् जिह्वापि द्वेधसे प्रसीद देवि पद्माक्षी मास्मां त्याक्षिः कदाचनः श्रीपराशर उवाच एवं श्रीः संस्तुता सम्यक् प्राह हृष्टा शतक्रतुं शृण्वन्ता सर्वदेवानां सर्वभूतस्थिता द्विज श्रीरुवाच परितुष्टास्मि देवेश स्तोत्रेणानेन ते हरेः वरं वृणीष्व यस्त्विष्टो वरदाहं तवागता इन्द्र उवाच वरदा यदि मे देवी वरार्हो यदि वाप्यहं त्रैलोक्यं न त्वया त्याज्य एषं मेस्तु वरः परः स्तोत्रेण यस्तवैतेन त्वां तुष्यस्तब्धिसम्भवे स त्वया न परित्याज्यो द्वितीयोऽस्तु वरो मम श्रीरुवाच त्रैलोक्यं त्रिदशः श्रेष्ठ न सत्यक्षामि वासव दत्तो वरो मयायं ते स्तोत्राराधनतुष्ट्या यश्च सायं तथा प्रातः स्तोत्रेणानेन मानवः स्तोष्यते चेन्न तस्याहं
भविष्यामि पराङ्मुखी। श्रीपराशर उवाच एवं वरं ददो देवी देवराजाय वै पुरा। मैत्रेय श्रीर्महाभागा स्तोत्राराधनतोषिता। भृगोख्यातां समुत्पन्ना श्रीः पूर्वमुदधेः पुनः। देवदानवयत्नेन प्रसूतामृतमन्थने। एवं यदा जगत्स्वामी देवराजो जनार्दनः अवतारः करोत्येषा तदा श्रेष्ठस्य हायिनी। पुनश्च पद्मा सम्भूता यदादित्यो भवद्धरिः। यदा च भार्गवो रामस्तदा भूद्धरणित्वियं। राघवत्वे भवत्सीता रुक्मिणी कृष्णजन्मनि। अन्येषु चावतारेषु विष्णुरेखानपायिनी। देवत्वे देवदेहेयं मानुषत्वे च मानुषी। विष्णुर्देहानुरूपां वै करोत्येषात्मनस्तनुं। यश्चैतशृणुया जन्म लक्ष्म्या पञ्च पठेन्नरः। श्रियो न विच्युतिस्तस्य गृहे यावत्कुलत्रयं। पठ्यते येषु चैवर्षे गृहेषु श्रीस्तवं मुने। अलक्ष्मीः कलहाधारा न ते स्वास्ते कदाचनः। एतत्ते कथितं ब्रह्मन् यन्मा त्वं परिपृच्छसि। क्षीराब्धोऽसिर्यथा जाता पूर्वं भृगुसुता सती। इति श्री विष्णुपुराणे महालक्ष्मीस्तोत्रं सम्पूर्णम्। अथ श्री सूक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं। यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम्। अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं। श्रियं देवीमुपह्वये श्रीर्मा देवी जुषतां। कां सोऽस्मितां हिरण्यप्रकारार्मार्दां ज्वलन्तीं तृप्तां तर्पयन्तीं। पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां। तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः। तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः। उपैतु मां देवसखः कीर्तिश्च मणिना सह। प्रादुर्भूतेऽस्मु राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुप्तिपाशामलां ज्येष्ठा अलक्ष्मीं नाशाम्यहम्। अभूतिसमृद्धिं च सर्वां निर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम्। ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं। मनसः कामनाकूतिं वाचः सत्यमसीमहि। पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दम। श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिक्लितवस मे गृहे। नीचदेवीं मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं। चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह। आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं। सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं। यस्यां हिरण्यं प्रभुतं गावो दास्योऽस्वान् विन्देयं पुरुषानहम्। यः शुचिप्रयतो भूत्वा
जुह्यादाज्यमन्वहम् सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् पद्मानने पद्म उरु पद्माक्षी पद्मसंभवे त्वं मा भजस्व पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदाये गोदाये धनदाये महाधने धनं मे जुषतां देवी सर्वकामाश्च देहि मे पुत्रपौत्रधनं धान्यं हस्त्यस्वादिगवे रथं प्रजानां भवसि माता आयुष्मन्तं करोतु मां धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते वैनतेय सोमं पीबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्य न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां त्रिसूक्तं जपेत् सदा वर्षन्तुं ते विभावरी दिवो अभ्रस्य विद्युतः रोहन्तु सर्वबीजान् यवब्रह्मा द्विषोजहि पद्मप्रिये पद्मिनी पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधस्त्व या सा पद्मासनस्था विपुल कटितटी पद्मपत्रायताक्षी गम्भीरावर्तनाभिस्तनभर नमिता शुभ्रवक्त्रोत्तरीया लक्ष्मीर्दिव्ये गजेन्द्रैर्मणिगण खचितैस्नापिता हेमकुम्भे नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपां कुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वराङ्कुशोपासमभीतिमुद्रां करैर्वहन्तीं कमलासनस्थां बालार्ककोटिं प्रतिभां त्रिनेत्रां भजेऽहमाद्यां जगदीश्वरीं त्वां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते नारायणि नमोऽस्तु ते नारायणि नमोऽस्तु ते सरसिजनिलये सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यं विष्णुपत्नी क्षमां देवीं माधवीं माधवप्रियां विष्णुः प्रियसखीं देवीं नमाम्यच्युतवल्लभां महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् श्रीवर्चस्यमायुष्यमारोग्य मा विधात् पवमान् महीयते धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः ऋणरोगादिदारिद्र्य पापक्षुदपमृत्यवः भयशोकमनस्तापा नश्यन्तु मम सर्वदा ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ शान्तिः शान्तिः शान्तिः।